पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। पठामि संस्कृतम्। श्रीगुरुभ्यो नमः। हरिः ओम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ वन्दे पार्वती परमेश्वरौ। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः अस्तु। धन्यवादः। सर्वेषां स्वागतं व्याहरामि। वाणी श्रीराम महोदय स्वागतम्। स्वगृहं प्राप्तवती वा महोदय? हाँ महोदय, अस्तु। गत सोमवासरे गतवती। उत्तमं महोदय। अस्तु, ध्येयमन्त्रस्य पठनं करोतु कृपया। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। धन्यवादः। धन्यवादः। ध्यानश्लोकाः कृपया कोऽपि अग्रे आगच्छन्तु। अहं पठामि वा महोदय? पठतु नम्बूरि महोदय। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्धधामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु ते व्यास विशालबुद्धे पुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः। प्रपन्नपारिजाताय तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्।
भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी स्तोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कटं नानाख्यानककेसरं हरिकथा सम्बोधनाबोधितम् लोके सज्जनषट्पदैरहरः पेपीयमानं मुदा भूयाद्भारतपङ्कजं कलिमलप्रध्वंसि न श्रेयसे मूकं करोति वाचालं पङ्गुल्लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। अस्तु, धन्यवादः महोदय। गीता माहात्म्य श्लोकानां पठनं कृपया कुर्वन्तु। कोऽपि इच्छन्ति वा? अहं पठामि महोदय। आम्, नम्बूद्रि महोदय वा पुनः कोऽपि नूतन? राजेश राजेश महोदय पठन्तु। गीताशास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णोः पदमवाप्नोति भयशोकादिवर्जितः। गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पुनर्जन्म कृतानि च। मलनिर्मोचनं पुंसां जलस्नानं दिने दिने सकृत् गीताम्भसि स्नानं संसारमलनाशनम्। गीता सुगीता कर्तव्या किमनैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्वाद्विनुसृता। भारतामृत सर्वस्वं विष्णोर्वक्त्राद्विनिसृतं। गीता गंगोदकं पीत्वा पुनर्जन्म न विद्यते। सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः। पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत्। एकं शास्त्रं देवकी पुत्रगीतम् एको देवो देवकी पुत्र एव। एको मन्त्रस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा। अस्तु, उत्तमं, धन्यवादः महोदय। अन्ते ध्यानश्लोकानां कृपया पठामि। कोऽपि नूतनः अस्ति चेत् उत्तमम्। अहं वीरबाब महोदय। वीरबाब महोदय पठन्तु। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। यः ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैः स्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामागाः। ध्यानावस्थितद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। अस्तु, उत्तमं महोदय, धन्यवादः। धन्यवादः। अस्तु, इदानीं पर्यन्तं वयं तु सर्वं समापितवन्तः।
किन्तु अत्र अवशिष्टानि 4 पाठाः एव सन्ति। पठित्वा अस्माकं समापनं कर्तुं शक्नुमः। गीतासोपानस्य पाठनं सम्पन्नं भवति इति। अस्तु। विभक्तयः लकाराः अपि वयं पठितवन्तः। अनन्तरम् अव्ययानि त्वा प्रत्ययम् अपि वयं पठितवन्तः। अनन्तरं यानि पाठ्यांशानि तत्र सन्ति तेषां सर्वाणां सम्यक्तया वयम् अध्ययनं कृतवन्तः। अस्तु, इदानीं 4 पाठाः एव अवशिष्टाः सन्ति, पठामः। अद्य आगच्छन्तु। तुमुन् इति प्रत्ययमस्ति। वयं पठितवन्तः त्वा इति प्रत्ययं। त्वा इति प्रत्ययस्य उपयोगम् अनन्तरम् इति सूचनां कर्तुं भवति। तुमुन् इति प्रत्ययस्य उपयोगं किमर्थम् इति वक्तुं भवति। अस्तु, अत्र शीर्षकम् अस्ति न त्वं शोचितुम् अर्हति। अत्र शोचितुम् इति तुमुन् अन्तपदमस्ति। न त्वं शोचितुम् अर्हसि इति कृष्णः अर्जुनं प्रति वदति, अर्जुनस्य कृते वदति। अस्तु, कृपया श्लोकं पठन्तु कोऽपि। वाणी जयराम वा नास्ति? वाणी मुरली, वाणी पठति वा? कक्षायाम् अस्ति वा नास्ति वा? कुत्रापि गतवती वा? अस्ति महोदय। कुत्र अस्ति? पाकशालायाम् अस्ति वा? कक्षाम् अस्मि। स्पीकर् अस्तु, न आन् आगच्छति। एवं वा? अस्तु, पठतु, श्लोकं पठतु। जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्मादपहरिहार्ये अर्थे नश्वं शोचितुमर्हसि। किम् एतत्? श्लोकं वा संस्कृतं वा? भाषा का भाषा? अस्तु, कवितां पठामि। अस्तु, पुनरेकवारं पठतु। जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्मादपहरिहार्येऽर्थे तस्मात् अपरिहार्येऽर्थे न त्वं शोचितुम् अर्हसि। क्षम्यतां महोदय। चिन्ता नास्ति। प्रथमवारं तु दोषाः भविष्यन्ति, द्वितीयवारं, तृतीयवारं, चतुर्थवारं तु सर्वं समीचीनं भवति, चिन्ता नास्ति। अस्तु, अत्र नम्बूरि महोदय अर्धं वक्तुं शक्नोति वा? महोदय, तात्पर्यं वदतु। तात्पर्यं जातस्य मने कोऽपि जन्म लेतुं मृत्युः निश्चितं। जन्मस्य मृत्युः निश्चितं, मृत्युश्च जन्मपि निश्चितं। अथ कारणात् शोचितुं नास्ति इत्यत्र कृष्ण भगवान् उपदेशं दत्तवान्। उत्तमम्। अस्तु, वाणी श्रीराम महोदय वक्तुमिच्छति वा? अस्तु, सर्वे जनाः जन्म लेते ही
तेन no, तस्य मृत्यु निश्चितः। మహోదయ హిందీలో వస్తుంది సార్. గ్యాప్ వచ్చింది మహోదయ, హిందీలో వస్తుంది. चिन्ता नास्ति. किं कर्तव्यं महोदय अत्र पश्यन्तु, अत्रापि प्रायः प्रबोधनवर्गः इति भवति संस्कृतभारत्याः. तत्र गच्छन्ति एकवारम्, अत्र समीचीनतया मुखे संस्कृतं प्राप्तुं शक्नुमः. अवश्यं शक्नोति. अस्तु अस्तु. जातस्य हि ध्रुवो मृत्युः. जातस्य इत्युक्ते यः जन्म प्राप्स्यस्य, यः जन्म प्राप्नोति, हि जन्म प्राप्नोति, यथा जन्म प्राप्नोति, मृत्युः ध्रुवः. ध्रुवो मृत्युः ध्रुवः इत्युक्ते निश्चितं, निश्चयं भवति इति. अत्र मृत्युः निश्चयं भवति. यः जन्म प्राप्तवान्, जन्मं प्राप्नोति, तस्य मृत्युः ध्रुवः. जातस्य हि ध्रुवः मृत्युः, ध्रुवं जन्म मृतस्य च. यः मरणं प्राप्नोति तस्य पुनर्जननं तु ध्रुवः एव, ध्रुवं भवति इति अत्र अर्थः. तस्माद् अपरिहार्येऽर्धे इत्युक्ते अपरिहार्यम् इत्युक्ते किम्? तस्य विषयस्य संभावना तु ध्रुवमेव. यस्य विषयस्य संभावना ध्रुवं भवति, तस्य विषयस्य संभावना विषये चिन्तयित्वा जनन मरण संसारम् इति, जनन मरण चक्रम् इति. तस्माद् अपरिहार्येऽर्थे जनन मरण चक्र विषये चिन्तयित्वा न त्वं शोचितुमर्हसि. तस्य विषये, जनन मरण संसार विषये त्वं किमर्थं चिन्तयति? एतत्तु ध्रुवमेव. जननं ध्रुवं, मरणं ध्रुवं, संसार चक्रं ध्रुवं, जनन मरण चक्रं ध्रुवम्. अतः तस्मात् यत् ध्रुवमस्ति तस्य विषये, तस्मात् न त्वं शोचितुमर्हसि. भवान् शोचितुं किमर्थं चिन्तयति? किमर्थं चिन्तयित्वा अन्यत् कार्यं कर्तुम् इच्छन्ति इति गूढार्थः. भवतः कार्यात् धावितुम् इच्छति इति अत्र गूढार्थः भवति. जातस्य हि ध्रुवो मृत्युः, ध्रुवं जन्म मृतस्य च. तस्माद् अपरिहार्येऽर्थे न त्वं शोचितुम् अर्हसि, अर्हता नास्ति इति अत्र. हि इत्युक्ते यथा जातस्य मृत्युः ध्रुवः, मृतस्य च जन्म ध्रुवं, तस्मात् एतस्मिन् अपरिहार्येऽर्थे त्वं शोचितुं न अर्हसि इति. अस्तु, धन्यवादः. आगच्छन्तु. तुमुन् प्रत्ययान्तानि पदानि अत्र बहूनि सन्ति. सम्भाषणमस्ति. कृपया सम्भाषणम् आगत्य पठन्तु. तुलसी महोदये पठति वा? नमस्कारं महोदय, अहमपि पठामि. आम्, मल्लीश्वरी महोदय, तुलसी महोदये मिलित्वा कृपया पठन्तु. बुद्धः लता इति. वृद्धः, आगच्छन्तु भगिनी. धन्यवादः महोदय. नूतनं गीतापुस्तकं क्रेतुम् इच्छामि. कतिभिः रूप्यकैः पुस्तकं लब्धुं शक्नोमि?
कियत् कियन्त कियन् कियन्मूल्यस्य पुस्तकं स्वीकृतम् इच्छसि? शतपर्यन्तं दातुं शक्नोमि महोदय। दातुं तत्र बहुविधानि पुस्तकानि द्रष्टुं शक्नोति। तेष्वेव वर्णमयम् एकं चेतुम् इच्छामि। जीवनं यशस्वी कर्तुं गीताध्ययनं कुरु। एवमेव अत्र कियन् मूल्यस्य पुस्तकम्, अत्र कियन् मूल्यस्य पुस्तकं स्वीकर्तुम् इच्छसि। अत्र पश्यामः चेत् क्रेतुं, क्रीणाति, क्रेतुं, लभते, लब्धुम्, अत्र स्वीकर्तुं, स्वीकरोति, स्वीकर्तुं, दातुं, ददाति, दातुं, द्रष्टुं, पश्यति, द्रष्टुं, चेतुं, चयति, चेतुं, चिनोति, चिनोति, चेतुं, कर्तुं, करोति, कर्तुम् इति तुमुन्नन्त तुमुन् प्रत्ययान्तानि पदानि एतानि सर्वाणि इति। अस्तु, अनन्तरं एकः सन्देशः महोदय। चेतुं करेक्ट् या चयतुं करेक्ट् वा? चेतुमेव पुस्तके दत्तमस्ति इति कारणात् चेतुमेव समीचीनम् इति। चयनं करोति, चिनोति, चेतुमेव, चिनोति, चेतुमेव। सेलेक्शन्। अन्यत् किमपि प्रायः भिन्न पदान्यपि सन्ति, किन्तु अत्र यस्मिन् वाक्ये प्रयोगं कृतं भवति तत्र द्रष्टव्यं खलु। तेषु एव वर्णमयम् एकं चेतुम् इच्छामि, वर्णमयं पुस्तकम् एकं चेतुम् इच्छामि इति। अस्तु, धन्यवादः। अहं न जानामि, प्रायः चयितुम् अस्ति वा अहं न जानामि, किन्तु चेतुम् अत्र दत्तमस्ति, अतः चेतुं शुद्धमेव। अस्तु, अनन्तरं कृपया पठन्तु। तुमुन् रूपाणि अत्र दत्तानि सन्ति। अहं पठामि महोदय। पठतु। लिखति लेखितुं, खादति खादितुं, क्रीडति क्रीडितुं, चलति चलितुं, धावति धावितुं, जानाति ज्ञातुं, हसति हसितुं, ददाति दातुं, तिष्ठति स्थातुं, पश्यति द्रष्टुं, गायति गातुं, शृणोति श्रोतुं, नयति नेतुं, आनयति आनेतुं, प्रविशति प्रवेष्टुं, विस्मरति विस्मर्तुं, उत्तिष्ठति उत्थातुं, गच्छति गन्तुं, उन्नयति उन्नेतुं, अनुकरोति अनुकर्तुं, आकर्षति आक्रष्टुं, वदति वदितुं, युध्यते योद्धुं, चिन्तयति चिन्तयितुं, भक्ष्यति भक्षयितुं, दहति दग्धुं, नृत्यति नर्तितुं, दण्डयति दण्डयितुम्। अस्तु, उत्तमं, धन्यवादः। वदितुं आर वक्तुम् अपि योजितुम् अर्हसि न? वक्तुम् अपि अस्ति, तुमुन् वदितुम् अपि अस्ति, द्वयोः प्रयोगं दृश्यते, अतः वदितुम् अपि शुद्धमेव। अस्तु, वदति वदितुम्। अत्र वक्तुं वदति किञ्चित् पश्यामः, दृष्ट्वा अहं स्थापयिष्यामि। वदति तु वदितुमेव, अत्र वक्तुं भिन्नमस्ति, किम् अहं न स्मरामि, दृष्ट्वा अहं स्थापयामि, समूहे स्थापयामि। अस्तु, अनन्तरं वचति वा महोदय? वचति, प्रायः वचति वक्तुं, वदति वदितुम् एव। अस्तु, धन्यवादः। वच् धातोः वक्तुं
अत्र वदति इति वद् धातोः वदितुम् अत्र धातुरूपम् आगच्छति खलु वद् वदितुम् इति अस्तु अनन्तरम् अत्र तुमुन्नन्तरूपस्य प्रयोगेन वाक्यद्वयम् एकं वाक्यं कृत्वा लिखत अत्र वाक्यद्वयं दत्तमस्ति धावकः धावति क्रीडाङ्गणं गच्छति अत्र कथं किमर्थम् इति किञ्चित् चिन्तनं कर्तुं शक्नुमः इत्युक्ते अत्र धावकः धावति किमर्थं धावति इत्युक्ते क्रीडाङ्गणं गत्वा क्रीडाङ्गणं क्रीडाङ्गणं गच्छति किमर्थं क्रीडाङ्गणं गच्छति धावितुं क्रीडाङ्गणं गच्छति किमर्थं नास्ति धावकः धावितुं क्रीडाङ्गणं गच्छति धावकः अस्तु अनन्तरवाक्यं पश्यामः बालकः पठिष्यति पुस्तकं स्वीकरिष्यति पुस्तकं किमर्थं स्वीकरिष्यति इति पठितुं स्वीकरिष्यति अस्तु प्रथमवाक्यमपि क्रीडाङ्गणं किमर्थं गच्छति धावितुं क्रीडाङ्गणं गच्छति इति अस्तु अनन्तरं शिशुः चलितवान् प्रयत्नं कृतवान् अत्र दत्तमस्ति उपरिस्थनवाक्ये तु भविष्यत्कालः अस्ति पठिष्यति इति किन्तु तुमुन् पश्यन्तु पठितुं पठ् धातोः तुमुन् इति प्रत्ययस्य योजनं कृत्वा पठितुम् अत्र पठिष्यति भविष्यत्कालः अस्ति किन्तु पठितुं पठ् धातोः तुमुन् प्रत्ययस्य योजनं कृत्वा पठितुम् इति आगच्छति शिशुः चालितवान् इति भूतकालपदमस्ति किन्तु अत्र किम् आगच्छति शिशुः चलितुं प्रयत्नं कृतवान् अत्र अस्तु अनन्तरं मातरः अर्चिष्यन्ति अर्चयितुम् अत्र अर्च धातोः अर्च पदस्य गणद्वयमस्ति प्रथमगणम् एवं दशमगणमपि अतः अर्चयितुम् अर्चितुं द्वयोः अपि सम्यक् एव भवति चिन्ता नास्ति अर्चयितुम् अर्चितुम् उपयोगं कर्तुं शक्नुमः प्रथमगणे प्रायः अर्चितुम् इति अस्ति दशमगणे प्रायः अर्चयति इति अत्र अर्चया भवति दशमगणे धातुः अर्चया भवति अर्चयितुम् इति उपयोगं कर्तुं शक्नुमः अस्तु भ्राता जलम् अपिबत् पाकशालाम् अगच्छत् पातुं पाकशालाम् अगच्छत् भूतकालमस्ति किन्तु तुमुन् तु कालं नास्ति इति आम् अव्ययमेव ते वैज्ञानिकाः भविष्यन्ति सम्यक् पठिष्यन्ति सम्यक् पठिष्यन्ति आम् इति अस्तु उत्तममस्ति अनन्तरम् आम् सैनिकाः कृपया युध्यन्ते रणाङ्गणं गच्छन्ति युध्यन्ते योद्धुं रणरङ्गं गच्छन्ति अस्तु वक्ता अवदत् सभाम् अगच्छत्
వదితుం వదితు వద धातु वद् धातु खलु अतः वदितुम् इत्येव वक्तुं नास्ति वदितुम् अत्र दोषमस्ति वक्तुं लिखामः चेत् दोषमस्ति वदितुं ध्यानं ददातु वद् धातु अस्ति अतः वदितुम् इति लेखनीयम् अस्तु युवत्यः गायन्ति मञ्चे तिष्ठन्ति मञ्चे तिष्ठन्ति गातुम् अत्र अभियन्ता भवनं निर्माति मानचित्रं लिखति अभियन्ता निर्मातुं उत्तमं रामस्य सेना लङ्कां गच्छति सेतुं निर्माति सेना लङ्कां गन्तुं सेनां सेतुं निर्माति भगिन्यः चाकलेहं खादन्ति आपणं गच्छन्ति खादितुम् आपणं गच्छन्ति उत्तमम् अस्तु अनन्तरं पुनः एवमेव अत्र पूरणीयं किन्तु अत्र बालिका इति दत्तमस्ति अनन्तरं गच्छति बालिका किमर्थं क्रीडाक्षेत्रं गच्छति खेलितुं क्रीडाक्षेत्रं गच्छति पुनः किमर्थम् उपाहारगृहं गच्छति किमर्थं काश्मीरं गच्छति काश्मीरं गच्छति किमर्थं मन्दिरं गच्छति अर्चितुं मन्दिरं गच्छति अत्र अर्चयति अर्चयति इति अस्ति चेत् अर्चयितुम् अर्चति इति चेत् अर्चितुम् किमर्थं विद्यालयं गच्छति पठितुं किमर्थं पत्रालयं गच्छति प्रेषयितुं पत्रालयं किमर्थं राष्ट्रपतिभवनं गच्छति मेलितुं राष्ट्रपतिभवनं गच्छति स्नातका भवति महाविद्यालयं किमर्थं गच्छति भवितुं महाविद्यालयं गच्छति आपणं किमर्थं गच्छति रसं पास्यति पातुम् आपणं गच्छति विपणिं किमर्थं गच्छति क्रेतुं विपणिं गच्छति अनन्तरं प्रकोष्ठं किमर्थं गच्छति लेखितुं प्रकोष्ठं गच्छति अस्तु तस्मादेव अधिकं नास्ति तुमुन्निति प्रत्ययस्य कष्टं नास्ति इति अत्र वाक्यद्वयं वयं पश्यामः चेत् किमर्थम् इति प्रश्नं कुर्मः चेत् तुमुन् योजयित्वा एकं वाक्यं वक्तुं शक्नुमः इति अत्र क्त्वा इति प्रत्ययस्य तु अनन्तरं किमपि कार्यं कृत्वा अर्थात् किमपि कार्यस्य अनन्तरं किमपि अन्यकार्यं करोमि इति वक्तुं कृत्वा करोमि इति आगच्छति अत्र तु किमर्थं करोति किमर्थम् इत्युक्ते कर्तुं करोमि इति आगच्छति अस्तु अनन्तरं नूतनपाठमस्ति किं सन्देहः अस्ति वा प्रायः भवन्तः सर्वे पठितवन्तः
किन्तु अत्र किमपि सन्देहः अस्ति चेत् पृच्छन्तु। कष्टं नास्ति इति कारणं भवन्तः सर्वे उत्तीर्णकौविदाः। कोऽपि नूतनः अस्ति चेत् प्रवेश अपि न उत्तीर्णः अत्र अस्ति चेत् तस्य कृते किञ्चित् कष्टं भवितुम् अर्हति। अस्तु, अनन्तरं नूतनपाठं पठामः। आम्, अतः यतः इति पाठस्य शीर्षिकः अस्ति अतः अस्मि लोके इति। कोऽपि श्लोकं पठन्ति कृपया? पठामि वा महोदय? आम्, पठन्तु। यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः। अस्तु, आम्, यस्मात् अक्षरम् अतीतः अहम्, अक्षरात् अपि च उत्तमः, अतः अस्मि लोके वेदे च प्रथितः पुरुषोत्तमः इति। यस्मात् अहं क्षरम् अतीतः। क्षरम् इत्युक्ते यस्य नाशनं भवति तस्य नाम क्षरम् इति। क्षरस्य अहम् अतीतः इत्युक्ते उत्तमः, उपरि अस्मि। क्षरस्य उपरि अस्मि, यत् अक्षरम् अपि च उत्तमः अस्मि। अक्षरमस्ति, अक्षरम् इत्युक्ते कालः। कालः अक्षरमस्ति, तस्यापि उपरि अहम् उत्तमः अस्मि। अतः लोके वेदे च पुरुषोत्तमः प्रथितः अस्मि। पुरुषोत्तमः इति अहं मां सर्वे वदन्ति पुरुषोत्तमः इति। कारणं किं? यस्मादहं क्षरम् अतीतः, अक्षरात् अपि उत्तमः, अतः एव लोके वेदे च पुरुषोत्तमः इति प्रथितः अस्मि इति श्लोकस्य सामान्य अर्थः। अस्तु, अस्तु, कृपया आगच्छन्तु, पठन्तु। अत्र प्रप्रथमं पठन्तु, अनन्तरं किञ्चित् विवरणं कर्तुं शक्नोमि। पठन्तु। सुरेखा महोदये, अनन्तरम् अत्र सुबोधः, सुरुचिः अपि आवश्यकम् अत्र। नमस्कारः महोदय, अहं सुरुचि। आदिलक्ष्मी वा समीरा वा? आदिलक्ष्मी। समीरा महोदय पठति वा? आं महोदय। समीरा महोदय, सुरेखा महोदय। आम्, अहं सुबोधः। सुरुचे, भवती कुत्र गच्छति? किम् आरोग्यं सम्यक् नास्ति? सुरुचि, आं भ्रातः, आरोग्यं सम्यक् नास्ति, अतः वैद्यस्य समीपं गच्छामि। एवम् अहमपि आगच्छामि वैद्यस्य समीपं। किमर्थं? किं जातं? भगिनी, मम पादे पीडा अस्ति, अतः अहमपि आगच्छामि। तर्हि आगच्छतु भ्रातः, शीघ्रं चलाव। आगच्छामि। हरि ओम्। आं महोदय। नमस्कारः। फोन् माडि। चतुर्वादनानन्तरं कृपया करिष्यतु। धन्यवादः। क्षम्यताम्, अभवत् वा पठनम्? आं अभवत् महोदय। अस्तु, अस्तु, धन्यवादः। अत्र अवधेयम् इति दत्तमस्ति।
सुलभतया वदामः चेत् कार्यकारणसम्बन्धः इति भवति। कार्यकारणसम्बन्धः अतः अत्र अतः इति कार्यकारणसम्बन्धः किम् इति वदामः चेत् किमपि वयं कार्यं कुर्मः, कार्यस्य कारणं भवति। गीतासोपानकक्षायाम् अहम् आगच्छामि। किमर्थम् आगच्छति? परीक्षा लेखितुम् अहम् अत्र आगच्छामि। अत्र कारणं किं? परीक्षा लेखनं कारणं भवति। नो चेत् गीतायाः ज्ञानं कारणं भवति। अस्तु, अत्र अतः इति प्रयोगं भवति। ज्ञानार्थं ज्ञानम् इच्छामि, अतः गीतासोपानं पठामि। अत्र कार्यं अतः कार्यं कारणम् अतः कार्यं। कार्यं किमस्ति? पठनमस्ति। पठनस्य कारणं किमस्ति? ज्ञानं। ज्ञानम् इच्छामि, अतः पठामि। पठनम् इति कार्यमस्ति। कारणम् अतः कार्यं करोमि इति अत्र सुलभतया वयं वक्तुं शक्नुमः। कारणमस्ति, अतः कार्यं करोमि। अत्र अन्यत् अस्ति यतः। यतः इति किं भवति? कार्यं करोमि। महोदय, किमर्थं कार्यं करोति? यतः ज्ञानं प्राप्तुं। किमर्थं कार्यं करोति? यतः। कारणं वदामि अनन्तरं। यतः एतत् कारणमस्ति इति करणं कार्यं, कार्यं करणम् इति कार्यकरणयोः सम्बन्ध सूचनार्थमेव अतः यतः इति प्रयोगं भवति, सर्वदा भवति इत्येव तत्र अवधेयम् इति दत्तमस्ति। अवधेयं किञ्चित् बृहत् रूपेण तत्र दत्तमस्ति, किन्तु एवत् विवरणं न आवश्यकं। कार्यं कारणम् इत्येव मनसि स्थापनीयं भवति। कार्यं कारणं। कार्यं करोमि, यतः कारणमस्ति। कारणम् अस्ति, अतः कार्यं करोमि इति एव। किञ्चित् चिन्तयन्तु, सुलभं भवति। अस्तु। अस्तु महोदय, चिन्ह सन्देहः। क्षम्यतां। पाकं करोमि, अतः अत्र भोजनार्थं पाकं करोमि। पाठस्य आरम्भमेव न अभवत्। इदानीं महोदय, भवान् वदति वा? शृणोतु। भवती उत्तीर्णकोविदा अस्ति, भवती जानाति। अस्तु, अत्र अजानन्तः सन्ति। अस्तु, अतः पाठस्य अन्ते प्रश्नं कुर्वन्तु। अस्तु। अस्तु, धन्यवादः। यानं शीघ्रं प्राप्तम्, अतः शीघ्रम् आगतः। अत्र शीघ्रम् आगतः, आगतः इति कार्यं। अत्र यानं शीघ्रं प्राप्तं शीघ्रं प्राप्तम् इति कारणम्, अतः शीघ्रम् आगतः इति। अत्र आगमनं कार्यं, शीघ्रं यानप्राप्तिः कारणम्। एतत् किञ्चित् द्रष्टव्यम्। अत्र कारणं किं, कार्यं किम् इति कृपया द्रष्टव्यं भवति। आगमनम् इति कार्यम्, अत्र आगतः। कारणं किं?
शीघ्रं प्राप्तम् यानं शीघ्रं प्राप्तम् इति कारणम् अतः एव अहं शीघ्रम् आगतवान् नो चेत् अहं विलम्बेन आगमिष्यामि किन्तु अत्र यानं शीघ्रमहं प्राप्तवान् अतः शीघ्रमहम् अत्र आगतवान् इति अत्र एतादृशस्य वाक्यद्वयस्य प्रयोगः यदा भवति तदा यत्र कारणवाक्यं पूर्वम् उच्यते कार्यवाक्यं च अनन्तरम् उच्यते तत्र कार्यवाक्ये अतः इति अव्ययपदं योज्यते अस्तु यथा अद्य शैत्यम् अधिकम् अस्ति अतः उष्णजलं पास्यामि अत्र एकः उष्णजलं पिबति उष्णजलं किमर्थं पिबति कारणं किम् अत्र कार्यं पास्यामि इति कारणमस्ति किमर्थं पानकार्यं करोति अत्र शैत्यं कारणमस्ति शैत्यं कारणमस्ति अतः एव सः जलम् उष्णजलं पिबति शैत्यं कारणम् उष्णजलपानम् उष्णजलं कार्यम् इति वयं वक्तुं शक्नुमः अस्तु अन्य उदाहरणान्यपि पश्यामः आम् कृपया कोऽपि आगत्य पठन्तु वाणी श्रीराम महोदय भीमः पाके आसक्तः अतः वल्लभः भूत्वा पाकशालां गतः धर्मराजः यूते इच्छुकः अतः सः कङ्कः भूत्वा महोदय भवती अत्र पश्यति वा स्क्रीन् पश्यति वा क्षम्यताम् यानं शीघ्रं प्राप्तम् अतः अहं शीघ्रम् आगतः विद्युत् नास्ति अतः व्यञ्जनं न भ्रमति सः सम्यक् पठितवान् अतः विषयं सम्यक् जानाति अस्य मूल्यम् अधिकम् अतः अहं न क्रीणामि अस्तु अत्रापि पश्यामः चेत् कार्यं कारणं वयं जानीमः कार्यं सामान्यतया एतदस्ति क्रियापदमेव कार्यं क्रिया इत्युक्ते कार्यमेव कार्यं करोमि अत्र आगमनकार्यं भ्रमणकार्यं ज्ञानकार्यं क्रयणकार्यम् इति कार्यं करोमि कारणं किं कारणं विद्युत् नास्ति अतः व्यजनं न भ्रमति सम्यक् पठितवान् एतत् कारणम् अतः सम्यक् जानाति मूल्यम् अधिकम् इति कारणम् अतः न क्रीणामि इति कार्यं भवति अस्तु धन्यवादः अनन्तरं कृपया कोऽपि आगच्छन्तु एम्.वि. राव् महोदय पठति वा आम् भीमः पाके आसक्तः अतः वल्लभः भूत्वा पाकशाला गतः अत्र कार्यं किं कारणं किं लघुरूपेण एकं पदं वदतु कार्यं किमस्ति कारणं किमस्ति कार्यं वल्लभः भूत्वा कारणं पाके आसक्तः आम् उत्तमम् अनन्तरं धर्मराजः जूते इच्छुकः अतः सः कङ्कः भूत्वा जूतेन क्रीडति जूते क्रीडति कार्यं जूते क्रीडति कार्यं
द्यूते इच्छुकं कारणं उत्तमं क्रीडति इच्छुकः कार्यं क्रीडति इच्छुकः अर्जुनः सङ्गीतप्रियः अतः बृहन्नला भूत्वा नृत्यं सह गीतं च पाठयति संगीतं पाठयति कार्यं सङ्गीतप्रियः कारणं संगीतप्रियः कारणम् अनन्तरं नकुलाय अश्वचारणं रोचते अतः दामग्रन्थी भूत्वा अस्य पालकः अभवत् अस्य पालकः अभवत् कार्यं अश्वचारणं रोचते कारणं सहदेवस्य गोपालने अभिरुचिः अतः तन्तिपालः भूत्वा गोपालकः अभवत् गोपालकः अभवत् कार्यं गोपालने अभिरुचिः कारणं उत्तमम् द्रौपदी केशकर्मणि कुशला अतः सैरेन्द्री भूत्वा सुदेष्णा रोचते सेवते सुदेष्णा सेवते कार्यं केशकर्मणि कुशला कारणम् कर्णः शक्तः आसीत् अतः ब्रह्मविद्यां विस्मृतवान् ब्रह्मविद्यां विस्मृतवान् कार्यं कर्णः शक्तः आसीत् कारणम् अहं न पश्यामि किञ्चित् उपरि एवं वा अस्तु चिन्ता नास्ति युद्धे बन्धून् दृष्टवान् अतः अर्जुनः विषण्णः जातः तत् वाक्यम् अहं न पश्यामि अस्तु बन्धून् दृष्टवान् विषण्णः जातः इति कार्यं विषण्णः जातः इति कार्यं बन्धून् दृष्टवान् इति कारणम् धन्यवादः अनन्तरम् अत्र यतः इदानीं पर्यन्तं किमस्ति कारणं कार्यं कारणं कार्यं कारणं कार्यं कारणम् अतः कार्यं कारणम् अतः कार्यं कारणम् अतः कार्यम् अत्र यतः इति प्रयोगे कार्यं यतः कारणं किं भवति कार्यं यतः कारणम् इति आगच्छति अस्तु अत्र प्रकोष्ठे अंधकारः नास्ति अत्र यदा वयं वर्णनं करिष्यामः तत्रापि किञ्चित् यतः प्रयोगस्य अर्थं भवति अत्र प्रकोष्ठे प्रकाशः अस्ति इति न प्रकोष्ठे अंधकारः नास्ति इति वाक्यमेव सम्यक् भवति अत्र कार्यं प्रकोष्ठे अंधकारः किमर्थं नास्ति अत्र पृच्छामः चेत् यतः दीपः ज्वलति प्रकोष्ठे प्रकाशः अस्ति तदपि समीचीनमेव किन्तु सामान्यतया अंधकारः नास्ति यतः दीपः ज्वलति प्रकोष्ठे अंधकारः नास्ति यतः दीपः ज्वलति इति अत्र कार्यमस्ति कारणं दीपः ज्वलति दीपस्य ज्वलनकारणेन एव अत्र अंधकारः नास्ति इति अस्तु आगच्छन्तु कृपया पठन्तु पठतु महोदय एषा बालिका स्वस्था यतः एषा प्रतिदिनं भ्रमणं करोति बालिका स्वस्था पुनः पठन्तु एषा बालिका स्वस्था यतः एषा प्रतिदिनं भ्रमणं करोति बालिका स्वस्था कार्यं प्रतिदिनं भ्रमणं करोति कारणम् अत्र प्रतिदिनं भ्रमणं करोति अतः एव सा बालिका स्वस्था अस्ति
स्वस्था कथमस्ति बालिका प्रतिदिनं भ्रमणं करोति अतः बालिका स्वस्था अस्ति। अरे बालिका स्वस्था कथमस्ति यतः एषा प्रतिदिनं भ्रमणं करोति इति अत्र यतः कारणम्। आम् अनन्तरं महोदय एषः बालकः अपि स्वस्थः यतः एषः अपि प्रातः भ्रमणं करोति। एषः बालकः अपि स्वस्थः कथं यतः एषः अपि प्रातः भ्रमणं करोति। अस्तु अनन्तरं महोदय दीपः न ज्वलति यतः विद्युत् नास्ति। न ज्वलति यतः विद्युत् नास्ति। अत्र पश्यन्तु अन्धकारः नास्ति यतः दीपः ज्वलति। अत्र दीपः न ज्वलति किमर्थं कारणं किं दीपः न ज्वलति कारणं किं यतः विद्युत् नास्ति इति कारणं कारणस्य सूचनार्थं यतः दीपः न अत्र दीपः न ज्वलति यतः विद्युत् नास्ति। आम् अस्तु अनन्तरम् अहम् अभ्यासं करोमि यतः सम्यक् संस्कृतं वक्तुम् इच्छामि। उत्तमम्। अनन्तरं वयम् एव परिवेषणं कुर्मः यतः अद्य अस्माकं पर्यायः अस्ति। अद्य अहं करोमि परिवेषणम् अहमेव करोमि अद्य। अरे किमर्थं किमर्थं भोः अद्य भवान् एव किमर्थं करोति परिवेषणं यतः अत्र कारणमस्ति यतः अद्य मम पर्यायः अतः अहमेव करोमि परिवेषणम् इति अत्र यतः कारणं कारणं किं कारणम् अद्य मम पर्यायः अस्ति इति कारणम्। आम् अनन्तरम् अद्य बुधवासरः अस्ति यतः ह्यः मङ्गलवासरः आसीत्। अस्तु धन्यवादः। अनन्तरम् अवधेयम् अत्र वाक्येषु कार्यवाक्यं प्रथमम् उक्तम् कारणवाक्यं च अनन्तरं यतः इति अव्ययस्य प्रयोगः कारणवाक्येन सह कृतः अस्ति। अहम् उष्णजलं पातुम् इच्छामि। अत्र सामान्यतया किमर्थं पातुम् इच्छति महोदय यतः अद्य शैत्यम् अस्ति सामान्यवाक्यमस्ति अहम् उष्णजलं पातुम् इच्छामि सामान्यवाक्यम् अस्तु पिबतु इति वक्तुं शक्नुमः मा पिबतु इति वक्तुं शक्नुमः किन्तु अरे कारणं किं महोदय किमर्थम् उष्णजलं पातुम् इच्छति यतः अद्य शैत्यम् अस्ति इति यतः मम खासः अस्ति यतः मम आरोग्यं सम्यक् नास्ति यतः मम अभ्यासम् अस्ति प्रातःकाले उष्णजलपानं मम अभ्यासः अस्ति यतः अहं पिबामि इति। अस्तु अनन्तरं यथोदाहरणं यतः योजयित्वा पठत। अन्य कोऽपि आगच्छति वा तुलसी महोदय वा आं वाणी मुरळी सः पञ्चवस्त्राणि धृतवान् यतः तत्र शैत्यम् अस्ति। पञ्चवस्त्राणि धृतवान् किमर्थं यतः तत्र शैत्यम् अस्ति कारणं शैत्यम् अस्ति। कृष्णः गीतम् उपदिष्टवान् किमर्थं यतः अर्जुनः विषण्णः कारणं। पुनः पठतु। कृष्णः गीताम् उपदिष्टवान् गीताम् उपदिष्टवान् गीतं नास्ति भगवद्गीताम् उपदिष्टवान्। आम् कृष्णः गीताम् उपदिष्टवान् यतः अर्जुनः विषण्णः कारणम् अर्जुनविषण्णः गीताम् उपदिष्टवान् कार्यं रोगमुक्तः भवति कार्यं यतः सः योगम् अनुसरति कारणम् अभ्यासेन मनगृह्यते कार्यं यतः तत् दुर्निग्रहं चलं कारणम्
अहं ते दिव्यं चक्षुः ददामि कार्यं यतः अनेन स्वचक्षुषा मां द्रष्टुं न शक्यसे कारणम्। कारणं किम्? एकं पदं वदतु। कार्यं किं, कारणं किम्? एकं पदमेव वदतु, सम्पूर्णवाक्यं नास्ति। अच्छा, अहं ते चक्षुः ददामि कार्यं। चक्षुः ददामि इति कार्यं मां द्रष्टुं न शक्यसे कारणं। मां द्रष्टुं तव वचनं करिष्ये कार्यं यतः मोहः नष्टः कारणम्। अहं ते हितं वक्ष्यामि कार्यं यतः त्वं मे प्रियः कारणम्। ऋषयः ब्रह्मनिर्वाणं लभन्ते कार्यं यतः ते क्षीणकल्मषाः कारणम्। त्वं शोचितुं न अर्हसि कार्यं यतः अयम् आत्मा अच्छेद्यः कारणम्। अस्तु, धन्यवादः। अनन्तरमपि एवमेव अस्ति अत्र वाक्यानां। श्रीकृष्णः मायया सूर्यम् आच्छादितवान्। अत्र श्रीकृष्णः किं कृतवान्? मायया सूर्यम् आच्छादितवान्। अत्र आच्छादितवान् इति कारणं भवति यतः जयद्रथस्य वधः कर्तव्यः इति कारणम्। अत्र कर्तव्यमस्ति, अतः महोदयः कृतवान्, आच्छादितवान्, वधः कर्तव्यः इति कारणात्। घटोत्कचम्। अस्तु, कोऽपि आगच्छन्ति कृपया? श्रीकृष्णः घटोत्कचं कर्णस्य समीपं प्रेषितवान् यतः अर्जुनः शक्त्यायुधात् रक्षणीयः। कारणं घटोत्कचं कर्णस्य समीपं प्रेषितवान्। कारणं वा? कारणं प्रेषितवान् तत् कार्यं प्रेषितवान् इति कारणं। कार्यं रक्षणीयः। कार्यं रक्षणीयः वा? कारणं रक्षणीयः वा? रक्षणीयः प्रेषितवान् कार्यं महोदय। रक्षणीयः कार्यं। प्रेषितवान् कार्यं वा कारणं वा? कार्यम्। अस्तु, रक्षणीयः प्रेषितवान् कारणम्। ओके, रक्षणीयः कार्यं। कन्फ्यूस्। प्रेषितवान् कार्यं महोदय। भवती गीतासोपान कक्ष्याम् आगच्छति। कार्यं वा कारणं वा? कार्यमस्ति। कारणं किमर्थम् आगच्छति? परीक्षार्थं वा ज्ञानार्थं वा आगच्छति, यत् कारणमस्ति। आगच्छामि यतः ज्ञानं प्राप्नोमि। तत्र कारणम् एतदस्ति खलु। ज्ञानं कथं प्राप्नोति? ज्ञानं प्राप्नोति कथं प्राप्नोति? कक्षायाम् आगत्य। अतः कक्षायाम् आगच्छामि। अत्र किञ्चित् भिन्नमस्ति कार्यं कारणम्। अत्र क्रियापदं वा
भूतकालं भविष्यत्कालं वर्तमानकालं वा इति नास्ति। कारणं किं कार्यं किं? कार्यमित्युक्ते अत्र क्रियापदं नास्ति। कार्यमित्युक्ते अहं किमपि प्रवृत्तिं दर्शयामि। अत्र प्रवृत्ति किं? पठनप्रवृत्ति वा, लेखनप्रवृत्ति वा, गमनप्रवृत्ति वा? प्रवृत्तिं दर्शयामि। तस्य कारणं किं? प्रवृत्तेः कारणं भवति भिन्न भिन्न। लेखनं करोमि, कारणं किं? किमपि कारणं भवति। जलं पिबामि, किमपि कारणं भवति। अस्तु, एतद् कार्यं कारणं। कारणं विना कार्यं न करोमि इत्येव। इति अतः जलं पिबामि, अतः उष्णता बाधते, उष्णतीव्रता न बाधते। अत्र जलं पिबामि इति कार्यं। कारणं किम्? उष्णस्य तीव्रता इति कारणं भवति। अस्तु, महोदय। इति एव। किञ्चित् किञ्चित् चिन्तनम् आवश्यकं। किञ्चित् चिन्तयन्तु, नो चेत् लिखन्तु वाक्यानि। कारणं किं, कार्यं किं, कारणं किं, कार्यं किं। तदनन्तरं कार्यं किं कार्यं करोमि, किमर्थं कार्यं करोमि, अत्र कारणं भवति। अतः यतः इति सुलभं भवति। अदि एतत् अत्यन्त सुलभं विषयमस्ति। कारणं करणं, कारणं करणम् इति एव। वाक्यद्वयं सामान्यतया दत्तं भवति। तत्र पश्यन्तु, कार्यं किं, कारणं किम् इति। तदनन्तरम् अतः वा यतः वा उपयोगं कर्तुं शक्नुमः। अस्तु, लेखनम् आवश्यकं। कृपया लिखन्तु। अतः यतः उपयोगं कृत्वा लिखन्तु कृपया। अत्र पश्यन्तु, यतः इति दत्तमस्ति। अत्र यतः इत्युक्ते कार्यं करोमि, कारणम् एतत् कारणमस्ति इति। अत्र सूर्यस्य आच्छादनं कृतवान्। मायाविशेषेण श्रीकृष्णः सूर्यस्य आच्छादनं कृतवान्। कारणं किं? किमर्थं कृतवान्? जयद्रथस्य वधः कर्तव्यः। जयद्रथस्य वधः कर्तव्यः अद्य। अत्र महाभारते पश्यामः चेत् अर्जुनः वदति, अस्य दिनस्य सायङ्कालात् पूर्वम् अहं जयद्रथस्य वधं न करोमि चेत् युद्धं त्यजामि इति। अतः कृष्णः किं करोति? मायया सूर्यम् आच्छादयति। मध्याह्नसमये वा सायङ्कालसमये वा सूर्यं किञ्चित् सूर्यास्तमयात् पूर्वमेव आच्छादयति। अर्जुनः चिन्तयति, सूर्यास्तमयम् आगच्छन् अस्ति, अतः जयद्रथं मारयामि इति गत्वा जयद्रथं मारयति इति एव अत्र कथा अस्ति। अस्तु, अतः कारणं किं? श्रीकृष्णः आच्छादनकार्यं किमर्थं कृतवान्? जयद्रथस्य वधार्थं। वधः कर्तव्यः इति कारणात्। अस्तु, अनन्तरं लोहभीमं धृतराष्ट्रस्य समीपं प्रेषितवान्। श्रीकृष्णः लोहभीमं धृतराष्ट्रस्य समीपं प्रेषितवान्। यतः भीमस्य रक्षणं कार्यम्। अत्र भीमस्य रक्षणं कर्तव्यम्। रक्षणकार्यम् अस्ति श्रीकृष्णस्य हस्ते, श्रीकृष्णस्य मस्तिष्के। भीमस्य रक्षणं मया कर्तव्यम्। किमर्थं रक्षणं कर्तव्यम्? अत्र धृतराष्ट्रस्य आलिङ्गनं भीमः प्राप्नोति चेत् मरणं प्राप्नोति। अतः
लोहभीमं प्रेषितवान्। अत्र कार्यमस्ति लोहभीमप्रेषणम् इति कार्यमस्ति। कारणं किं? भीमस्य रक्षणं, भीमस्य रक्षणं कार्यम् इति। आम्, अत्र कार्यं कार्यं नास्ति, कारणं भीमस्य रक्षणं कर्तव्यम् इति। आम्, अनन्तरं श्रीकृष्णः अश्वत्थामा हतः इति वाचितवान् यतः द्रोणाचार्यः मारणीयः। द्रोणाचार्यस्य मरणम् आवश्यकम् इति चिन्तयित्वा वाचितवान्, सः न उक्तवान्, धर्मराजेन वाचितवान्। अस्तु, अनन्तरं श्रीकृष्णः पाण्डवान् अन्यत्र नयति यतः द्रोणपुत्रस्य कुटिलताम् ऊहितवान्। अस्तु, अत्र अश्वत्थामा कुटिल उपायं कृतवान्। तस्य उपायात् रक्षणाय पाण्डवान् अन्यत्र नयति। अत्र अन्यत्र नयति इति कार्यम्। कारणं किम्? अश्वत्थामस्य कुटिल उपायस्य रक्षणाय इति वक्तुं शक्नुमः। अस्तु, अस्तु, लघुपाठानि एव गतपाठौ। अस्तु, अनन्तरं सम्बोधनम् इति भवन्तः उत्तमतया जानन्ति इति चिन्तयामि, परन्तु सम्बोधनं किञ्चित् कष्टं भवति। अकारान्त पुंलिङ्ग, उकारान्त पुंलिङ्ग, इकारान्त पुंलिङ्ग, एवमेव स्त्रीलिङ्ग पदयोः नपुंसकलिङ्गपदयोः अपि किञ्चित् कष्टं भवति इति अत्र एतदपि पाठमस्ति, पश्यामः। सम्बोधन प्रथमा विभक्तिः इति तस्य नाम। प्रथमा विभक्तेः भागमेव सम्बोधना विभक्तिः भवति। तस्य रूपाणि पश्यामः चेदपि प्रथम वचने एव भिन्नं रूपं भवति। द्विवचने बहुवचने तु समानं भवति इति वयं ज्ञातुं शक्नुमः। प्रथम एकवचने एव भिन्नं रूपं भवति इति तत्रैव किञ्चित् ध्यानं दातव्यं भवति। अस्तु, सम्बोधन प्रथमा विभक्तिः। अस्तु, आगच्छन्तु, कृपया श्लोकं पठतु लक्ष्मी सुरेश महोदय। एकं निमेषम्। अत्र किमपि सन्देहः अस्ति वा अतः यतः विषये? नो चेत् पूर्वस्मिन् पाठे अपि सन्देहः अस्ति चेत् कृपया पृच्छन्तु। अत्र कोऽपि पृष्टवती सन्देहः अस्ति इति? नास्ति वा? अस्तु, धन्यवादः। पठतु महोदय, क्षम्यताम्। सकेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सकेति अजानता महीनां तदेवं मया प्रसादत् प्रणयेन वापि। पुनः पठन्तु महोदय। सकेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सकेति अजानता महीमानं तदेवं मया प्रमादात् प्रणयेन वापि। पुनरेकवारं पठति वा? आम् महोदय। सकेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सकेति
अजानता महिमानं तदेवं मया प्रमादात् प्रणयेन वापि। उत्तमं, धन्यवादः। तवेदं लक्ष्मी आम्, महोदय तदेवम् इति उक्तवती। तवेदम् अजानता महिमानं तवेदम्। तवेदम् हा। अस्तु अस्तु, धन्यवादः। धन्यवादः। अत्र भवन्तः जानन्ति एव, एकं कोऽपि अत्र आङ्ग्लमाध्यमे लिखितवान्, सर्वाणि भिन्नं भिन्नमेव। अत्र स्पेल्लिङ्ग् इति वदामः चेत् आङ्ग्लमाध्यमे स्पेल्लिङ्ग् भिन्नं भिन्नं लिखित्वा अपि तत्र वाक्यं लिखति, किन्तु मस्तिष्कं तु सम्यक्तया पठति। एवमेव अत्र तवेदं तदेवमेव आगच्छति। अस्तु, चिन्ता नास्ति। अस्तु, धन्यवादः। अनन्तरं सखेति मत्वा, सखेति सखा इति मत्वा प्रसभं, प्रसभम् इत्युक्ते किं वदामः, झटिति। अत्र अनादरम् इति नास्ति, अनादरेण अहम् उक्तवान् इति नास्ति, अनादरं नास्ति। अत्र सखा इति विचिन्त्य, सखा विषये रे गोपाल, रे कृष्ण इत्यादि मत्वा प्रसभं यत् उक्तं मया उक्तम्, अहं किमपि उक्तवान्। किम् उक्तवान्? हे कृष्ण, हे यादव, हे सखे इति उक्तवान् अहम्। अत्र सम्बोधनमस्ति। हे कृष्ण, हे यादव, हे सखे इति अहम् उक्तवान्। किमर्थम् उक्तवान्? किं कारणात् उक्तवान्? अजानता महिमानं तव इदं, तव इदं महिमानं अजानता, अज्ञानकारणात् अहं न जानामि। भवान् एवमस्ति, परमात्मा अस्ति, भगवान् अस्ति इति अहं न जानामि। अजानता एव इदं महिमानं, तव इदं महिमानं अजानता मया प्रमादात् प्रणयेन वा अपि। प्रमादात् एवमेव, प्रणयेन इत्युक्ते प्रेम्णा मया उक्तं, नो चेत् प्रमादात् झटिति मया उक्तम् अभवत्। किन्तु एतदस्ति, एवं मा चिन्तयतु कृष्ण, एवं मा चिन्तयतु। अहम् उक्तवान् एवमेव, यत् मम मनसि आगतं तदेव अहम् उक्तवान्। कारणं किं? सखेति मत्वा, सखा इति मत्वा अहम् उक्तवान्। किं किम् उक्तवान्? हे कृष्ण, हे यादव, हे सखे इति इति मया उक्तम्। अजानता इति अत्र तात्पर्यं भवति। तव इदं महिमानम् अजानता मया प्रमादात् प्रणयेन वा अपि। हे कृष्ण, हे यादव, हे सखे इति मत्वा प्रसभं यदुक्तम् इति दोषमेव अहं चिन्तयामि, अहं दोषं कृतवान् इति अत्र अर्जुनः कृष्णं प्रति वदति। अत्र सम्बोधनपदानि पदत्रयम् अत्र सन्ति। हे कृष्ण, हे यादव, हे सखे इति सम्बोधनत्रयम् अत्र अस्ति। धन्यवादः। अग्रे गच्छामः। प्रसभः क्या? हरि ओम्। प्रसभम् अर्धं का? महोदय, प्रसभम् अर्धं का? प्रसभम् इत्युक्ते झटिति, नो चेत् विना चिन्तनं।
प्रसभम् इत्युक्ते निन्दा नास्ति। अत्र सखा इति अहं चिन्तितवान्, मम मनसि किमपि आगतम् अहम् उक्तवान् इत्येव। ओके। अस्तु। अत्र पश्यामः पुंलिङ्गं महोदय, स्त्रीलिङ्गम्। एक संशय, सखे वा सखा वा? सखे। सखे एव सखे वा? सखे वा? सखे एव सखे वा। अत्र एकं वक्तुमिच्छामि। अत्र किं भवति, एतत्तु भिन्नप्रयोगं भवति। भिन्नप्रयोगम् इत्युक्ते व्यासमहर्षिणा एतत् प्रयोगमस्ति। वयं तु व्याकरणं जानीमः, किन्तु अत्र यतः व्यासमहर्षिणा प्रयोगमस्ति अतः एतत्तु समीचीनम् इति वक्तव्यं भवति। सखे इति यान्तावान्तसन्धिः भवति, किन्तु अत्र गुणसन्धिः। दोषं वा? दोषं नास्ति। अत्र अष्टाध्याय्यां पश्यामः चेत् महोदय, सखा प्लस् इति सखेति नास्ति। नास्ति। सखे सखे इति सखे इति सखेति। अत्र प्रथमपर्यायं सखेति इति अस्ति, एतदस्ति सखा इति। सखेति गुणसन्धिः। किन्तु अत्रापि सखी इति पुंलिङ्गपदं पश्यामः चेत् सम्बोधनं सखे इति। अतः कृष्णः खलु, अतः पुंलिङ्गपदं पुंलिङ्गसखीपदस्य सम्बोधनपदं भवति सखे। किन्तु सखे प्लस् इति सखेति कथं? किन्तु व्यासमहर्षिणा गुणसन्धिः कृतं। किं वक्तुं शक्नुमः? अतः एतत् समीचीनं, दोषं नास्ति इति। अत्र पाणिना एवमुक्तम्, आर्षप्रयोगः इत्युक्ते ऋषिणा प्रयोगं यदस्ति तत् समीचीनं, तत्र दोषं नास्ति इति। अस्तु, धन्यवादः। अस्तु, अनन्तरं पुंलिङ्ग स्त्रीलिङ्ग नपुंसकलिङ्गानां सम्बोधनं पश्यामः। अम्ब इति। अत्र पश्य, राजन्, राजा इति राजन्, शृणु, पाञ्चाली, किमहं गच्छामि। अत्र अवधेयम् इति किञ्चित् पश्यामः। सम्बोधनरूपस्य प्रयोगः सूचनार्थं भवति। सूचनार्थम् इत्युक्ते आह्वानाय इति वक्तुं शक्नुमः। सूचनार्थं सम्बोधनरूपस्य प्रयोगः भवति। सामान्यतः एतदर्थम् आश्चर्यार्थकम् इति चिह्नस्य अल्पविरामस्य चिह्नस्य वा उपयोगः भवति, किन्तु संस्कृतमाध्यमे न भवति इति मम मतिः। संस्कृतमाध्यमे चिह्नानि सन्ति वा, आश्चर्यार्थकम् एवं अल्पविराम चिह्नानि सन्ति वा अहं न जानामि, किन्तु मम मतिः न सन्ति इति। अस्तु, उपयोगः भवति यथा मित्र, सखी, पुत्री, पुत्रा इत्यादि। अस्तु, अत्र सखी इति स्त्रीलिङ्गम्। अस्तु, अनन्तरं सम्बोधनरूपात् पूर्वं भोः, हे, रे, अये, अयि इति वयम् उपयोगं कर्तुं शक्नुमः। अत्र पश्यन्तु,
भवन्तः सर्वे जानन्ति एव सुलभ गीतानि सन्ति संस्कृतगीतानि संस्कृतगीतानां तु प्रयोगः अस्ति रे इति प्रयोगः मानससञ्चर रे इति सम्बोधनम् अत्र मानस इति सम्बोधनपदं सञ्चर इति मध्यमपुरुषैकवचनं मानससञ्चर रे इति गीतं वयं सर्वे जानीमः मानससञ्चर रे इति अत्र रे इति प्रयोगमस्ति एवमेव स्मरवारं वारम् इति एकं गीतमस्ति तत्रापि स्मरवारं वारं अनन्तरं किमस्ति कोऽपि जानन्ति वा चेतस उत्तमं नन्दकुमार चेतस स्मर नन्दकुमारम् अत्रापि चेतस इति सम्बोधनपदमस्ति अस्तु अत्र भोः मित्रा इति प्रयोगमस्ति हे सखी रे पुत्रा रे पुत्री इत्यादि प्रयोगः ऐ भोः इति अपि प्रयोगम् अस्ति सम्बोधनरूपात् पूर्वम् इति ज्ञायते पूर्वं भवति भोः पुत्र भोः राम इति अनन्तरं सामान्य संबोधनानि पुरुषम् उद्दिश्य मित्रा महिलाम् उद्दिश्य सखी भगिनी सामान्यं भोः ऐ भोः तत्र सामान्यम् इत्युक्ते पुरुषः वा महिला वा नपुंसकलिङ्गं वा अपि भोः ऐ भोः इति वयं वक्तुं शक्नुमः किन्तु पुरुषम् उद्दिश्य मित्र महिलाम् उद्दिश्य सखी भगिनी इति प्रयोगम् अस्ति अस्तु अनन्तरं आदरसूचनार्थं नामसूचकपदेन सह अत्र सम्बोधनमेव किन्तु नामपदं यत्र भवति तत्र योजयित्वा एव उपयोगं कर्तुं शक्नुमः इति अत्र वर्य महोदय महाशय महाभाग शब्दाः योज्यन्ते यथा राजेशवर्यः सुधीरवर्य राकेश महाशय आशुतोष महाभाग इति वयं वक्तुं शक्नुमः अत्र वर्यः इति वदामः चेत् बहुवचनं भवति वा वर्याः राजेशवर्याः इति अपि वयं वक्तुं शक्नुमः अत्र अधिकगौरवसूचनार्थम् अत्र शङ्करभगवत्पादवर्याः इति वदामः वर्यः इति कदापि न वदामः शङ्करभगवत्पादः महानुभावः एवमेव श्रीकृष्णवर्यः इति न वदामः श्रीकृष्णवर्याः इत्येव वदामः अत्र बहुवचनपदस्य सम्बोधनबहुवचनपदस्य उपयोगं कुर्मः अस्तु अनन्तरं स्त्रीलिङ्गे प्रायः वर्या महोदया भगिनी शब्दाः योज्यन्ते यथा लतावर्ये रेखा महोदये लक्ष्मी भगिनी इत्यादि पदानां प्रयोगं भवति नामनिर्देशं विना नामनिर्देशं पुंलिङ्गे मान्य आर्य श्रीमन् इति वक्तुं शक्नुमः स्त्रीलिङ्गे मान्ये आर्ये भगिनी इत्यादीनि प्रयुज्यन्ते अस्तु पुनरेकवारं पश्यामः चेत्
सम्बोधनरूपाणि मित्र सखी पुत्री पुत्र सम्बोधनरूपाणि रूपात् पूर्वं भोः हे रे अये अपि अये अयि उपयोगं कर्तुं शक्नुमः। अनन्तरं मित्र स्त्रीलिङ्ग पुंलिङ्ग नपुंसकलिङ्ग मित्र सखी भगिनी भोः अयि भोः इति। अनन्तरम् आदरपूर्वकं वर्य अनन्तरं महाशय महाभाग इति अत्र बहुवचनप्रयोगमपि दृश्यते। अनन्तरं स्त्रीलिङ्गे महोदया भगिनी वर्या इति अत्रापि बहुवचनप्रयोगं दृश्यते। नामनिर्देशं विना वयं सम्बोधनं कर्तुं मान्य आर्य श्रीमन् मान्ये आर्ये भगिनी इत्यादि। अस्तु अस्तु अनन्तरं कृपया पठन्तु। अत्र अम्ब सीता अम्ब सीते इति सम्बोधना अस्ति खलु? आम् अम्ब अम्ब एव। अम्ब एव अत्र सम्बोधन तु अम्ब एव। किमर्थं पश्यामः। साक्षात् अहं न जानामि किन्तु अत्र अम्ब एव। अस्माकं गीता श्लोकानि सन्ति खलु, अम्ब त्वामनुसन्दधामि इति आगच्छति। अत्र आर्षप्रयोगं वा नो चेत् किमपि कारणमस्ति वा इति पश्यामः। अस्तु अस्तु महोदय, उत्तमप्रश्नः अस्ति। पश्यन्तु कृपया, अहमपि पश्यामि, दृष्ट्वा समूहे स्थापयामि। अम्ब त्वामनुसन्दधामि भगवद्गीते, अत्र अम्ब एव, अम्बे नास्ति अत्र। अस्तु धन्यवादः। अत्र पश्यन्तु, द्विवचनं बहुवचनं तु पठनस्य आवश्यकता न भवति, किन्तु पुत्रः पुत्र, मान्या मान्ये, अम्बा अम्ब, लक्ष्मीः लक्ष्मी, गौरी गौरी, पिता पितः, माता मातः। अत्र ऋकारान्तशब्दानां किं भवति, अत्र विसर्ग आगच्छति। मातृशब्दमस्ति अतः मातः। उकारान्तशब्दानां गुरो, उकारान्तम् ओकारान्तं भवति। मित्रं मित्र, अत्र नपुंसकलिङ्गशब्दं मित्रं मित्र इति भवति। मुनिः मुने, पुनः इकारान्तम् एकारान्तं भवति। मन्त्री मन्त्रिन् इति। राजा राजन्, श्रीमान् श्रीमन् इति भवति। अस्तु, अत्र भगवद्गीतां पश्यामः चेत् भगवद्गीता मध्ये अपि भगवद्गीतायाम् एतानि सम्बोधनपदानि कुत्र सन्ति इति अवलोकयन्तु। अत्र भगवद्गीताम् एकवारं पठति चेत् प्रथमाध्यायं पठतु, तत्रैव बहूनि सम्बोधनपदानि दृश्यन्ते। सञ्जय सञ्जय उवाच, सञ्जय सञ्जयः उवाच, तत्र सम्बोधनं नास्ति, किन्तु अग्रे प्राप्तुं शक्नुमः। द्विजोत्तम महीपते, अच्युत भारत, केशव मधुसूदन, जनार्दन माधव, हरिसूदन, एतानि सर्वाणि बहवः तु अकारान्त, रामः इव, एतानि सर्वाणि रामशब्दः एव। अत्र किमपि कष्टं नास्ति, किन्तु अत्र महीपतिः, अत्र महीपते इकारान्तः ए भवति, उकारान्तः ओ भवति इति। परन्तप कौन्तेय, कुरुनन्दन, धनञ्जय, पार्थ, पुरुषर्षभ, सर्वाणि अकारान्त। अनघ अर्जुन, महाबाहो, अत्र महाबाहुः उकारान्तपदमस्ति, महाबाहो। पाण्डव कुरुसत्तम,
अस्तु अनन्तरम् एकवारं पश्यामः ऋषिकेशः अत्र ऋषिकेश योगी किं भवति कोऽपि वक्तुं शक्नोति वा योगी योगिन् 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 उत्तमं योगिन् इक्ष्वाकुः इक्ष्वाको गुरु यत्र कुत्रापि वू भवति अनन्तरं प्रत्ययस्य कारणात् ओ भवति इक्ष्वाको गुणसन्धि भवति ओ भवति अस्तु अनन्तरं सव्यसाची सव्यसाचिन् यत्र ईकारान्तः आगच्छति तत्र सव्यसाचिन् अनन्तरं युधामन्युः विसर्ग न भवति युधामन्यो सुभद्रा सीता इत्यादि कुन्ती गौरी सरस्वती नमस्तुभ्यं सरस्वती नमस्तुभ्यम् इति भगवान् अत्र दीर्घं न भवति भगवान् भगवन् कर्ता ऋकारान्त पदं भवति तत्र किं भवति विसर्ग भवति कर्तः धाता गुडाकेशः रामः महाबाहो इति अस्तु धन्यवादः अद्य समापनं कुर्मः वा समयमस्ति अग्रे गच्छामः किञ्चित् न्यूनातिन्यूनं पाठं पठामः कृपया आगच्छन्तु कोऽपि अहं पठामि शिरीषा महोदय पठन्तु मत्स्यदेशस्य महाराजः विराटः पाण्डवाः अज्ञातवाससमये विराटराजस्य आस्थाने प्रच्छन्नरूपेण आसन् त्रिगर्तनरेशः सुशर्मा विराटराज्यस्य गोसम्पत्तिम् अपहर्तुं तत्र आगच्छति विराटः युद्धार्थं सन्नद्धः भवति पाण्डवाः अपि तेन सह युद्धार्थं गच्छन्ति पाण्डवानां साहाय्येन विराटः युद्धे जयं प्राप्नोति सः त्रिगर्तं गच्छति अनन्तरे कौरवाः ससैन्यं विराटनगरम् आगत्य गोधनम् अपहरन्ति तदा गवाध्यक्षः रक्षणाय राजकुमारम् उत्तरं निवेदयति उत्तरः वदति यद्यपि अहं युद्धे कुशलः तथापि इदानीं न गच्छामि यतः इदानीं मम सारथिः नास्ति यदि सारथिः अस्ति तर्हि अहं युद्धार्थं गमिष्यामि दुर्योधनं भीष्मं कर्णं द्रोणं च विद्राव्य गोधनं रक्षिष्यामि इति तदा सैरन्ध्री वदति अत्र बृहन्नला या अस्ति पूर्वं सा अर्जुनस्य सारथिः आसीत् तां नय इति ततः सा एव बृहन्नलां तत्र आनयति बृहन्नला वदति गीतं नृत्यं वाद्यं वा करिष्यामि सारथ्यं कथं करिष्यामि इति उत्तरः वदति
गायकः नर्तकः च अनन्तरं भव इदानीं तु सारथिः भव इति अस्तु ततः बृहन्नला धन्यवादः महोदय। अनन्तरं कः उक्तवान्? अहम् आं महोदय पठतु महोदय। ततः बृहन्नल रथम् आरूढ्य अश्वं प्रेरयति, किन्तु युद्धभूमौ विशालं कुरुसैन्यं दृष्ट्वा उत्तरः हतोत्साहः भवति। सः वदति, मम पिता त्रिगर्तदेशं गतवान् अस्ति, सर्वमपि सेनां सह नीतवान् अस्ति। अहम् एकः बालः एतान् अस्त्रकोविदान् प्रतिरोद्धुं न शक्नोमि। बृहन्नले निवर्तस्व इति। बृहन्नला वदति, स्त्रीणां पुरतः बहु जल्पसि, इदानीं कथं युद्धं न करोषि? यदि न युध्यस्य तर्हि सर्वे प्रहसिष्यन्ति इति। ये केपि हसन्तु, कोऽपि हसन्त केपि हसन्त केपि हसन्तु, ये इति बहुवचनं खलु महोदय? ये केपि हसन्तु, मम चिन्ता नास्ति इति उक्त्वा उत्तरः रथात् अवतीर्य अधावत्। बृहन्नला तु एषः धर्मः न, क्षत्रियः कदापि पलायनं न करोति, युद्धमेव श्रेयः न पलायनम् इति मम अनुधावति, केशेषु गृह्णाति च कथा। तदा उत्तरः वदति, तुभ्यं 100 सुवर्ण नाणकानि ददामि, 8 मणीन् ददामि, उत्तमं रथम् अश्वान् गजान् च ददामि, मां मुञ्च इति। मास्तु चिन्ता, अवाम् अग्रे गच्छाव, त्वं मम सारथी भव, अहं युद्धं करिष्यामि इति उक्त्वा बृहन्नल तं रथम् आरोपयति। अस्तु, धन्यवादः महोदय। अनन्तरं लक्ष्मी सुरेश महोदय। महोदय, ततः तौ श्मशानभूमिं गच्छतः तत्र शमीवृक्षे पाण्डवैः पूर्वं रक्षितानि आयुधानि गृह्णीतः। तदा उत्तरः जिज्ञासया, को भवान् इति बृहन्नलां पृच्छति। बृहन्नला, अहम् अर्जुनः। युधिष्ठिरः, भीमः, नकुलः, सहदेवश्चापि तव पितुः आश्रिता एव सन्ति इति वदति। तदा उत्तरः धैर्यं प्राप्नोति। ततः प्रवृत्ते युद्धे अर्जुनः भीष्मद्रोणकर्णादिसहितान् कौरवान् पराजित्य विराटराज्यस्य गोधनं रक्षति। तावता पाण्डवानाम् अज्ञातवासः अपि समाप्तः भवति। विराटराज्यस्य स्वपुत्रायाः उत्तरायाः विवाहम् अर्जुनस्य पुत्रेण अभिमन्युना सह कारयति। धन्यवादः। विराटराजः स्वपुत्र्याः उत्तरायाः विवाहम्। अस्तु, चिन्ता नास्ति, धन्यवादः। अद्य समापनं कुर्मः। अत्र पुनरेकवारम् अहं वक्तुमिच्छामि, अस्माकं परीक्षा दिनाङ्कः तु अन्तिमरविवासरः इति कृपया भवन्तः सर्वे ज्ञातवन्तः इति अहं चिन्तयामि। प्रप्रथमविषयं। द्वितीयमस्ति, शुल्कं 350 कृपया प्रेषयितुं शक्नुवन्ति। संख्याः प्रायः भवन्तः सर्वे जानन्ति एव।
यत्र भवन्तः सर्वे प्रवेश परिचय शिक्षा इत्यादि पुस्तकान् प्राप्तवन्तः संस्कृतभारत्याः कार्यालयसङ्ख्या अस्ति तत्र तस्मिन् सङ्ख्यायामेव शुल्कं प्रेषयित्वा तत्र एव वाट्सप् माध्यमे पत्रालय पञ्जीयनसङ्ख्या यदस्ति तत् सूचयिष्यन्तु। पत्रालयपञ्जीयनसङ्ख्या नास्ति चेत् भवन्तः जानन्ति खलु प्रवेश परिचय शिक्षा कोविद इत्यादि परीक्षाणां पत्रालयसङ्ख्या पञ्जीयनसङ्ख्या अस्ति रिजिस्ट्रेशन् नम्बर् तत् सूचयिष्यन्तु। अनन्तरं धनप्रेषण ध्वनि चित्रमुद्रणं स्वीकृत्य कार्यालयस्य सङ्ख्यां प्रति प्रेषयन्तु कृपया। अस्तु। अनन्तरं ये परीक्षां लेखितुम् इच्छन्ति ते मणिकोण्डा कार्यालयं गन्तुं शक्नुवन्ति। ये न शक्नुवन्ति ते आन्लैन् माध्यमे अपि लेखितुं शक्नुवन्ति। आन्लैन् माध्यम परीक्षा विषये अपि त्वरया सूचनां दद्मः। अत्र अस्मिन् चक्रे विलम्बः जातः कारणं तु एवमस्ति अस्माकं संस्कृतभारत्याः केन्द्रीयजनाः किञ्चित् परिवर्तनं कर्तुं चिन्तयन्तः सन्ति। इदानीं पर्यन्तं परिवर्तनविषये निश्चितं न जातम्। अतः एव पुनः गतचक्रे यत् विधानम् अनुसरितवन्तः तदेव अस्मिन् चक्रे अपि करिष्यन्ति। आगामिचक्रात् इत्युक्ते जान्युवरि तृतीय रविवासरे भविष्यति आगामिचक्रात्। तस्मिन् समये किं भवति इति तस्मिन् समये एव वयं जानीमः इति सूचना अस्ति। किमपि प्रश्नः अस्ति चेत् कृपया पृच्छन्तु। वैवा भविष्यति वा महोदय? आं महोदय। वैवा न भविष्यति अस्मिन् चक्रे वैवा नास्ति इति। महोदय हाल् टिकेट् कदा भवति? हाल् टिकेट् अपि न भवति महोदय। अत्र भवतः पञ्जीयनसङ्ख्या अस्ति खलु 300 शुल्करूपेण गूगल् पे वा फोन् पे वा UPI माध्यमे प्रेषयन्तु। तदनन्तरं कार्यालयस्य सङ्ख्या अस्ति खलु तत्र वाट्सप् माध्यमे पत्रालय पञ्जीयनसङ्ख्या एवं शुल्कप्रेषण चित्रमुद्रणमपि प्रेषयन्तु। स्क्रीन्शाट् स्वीकृत्य प्रेषयन्तु। अत्र पर्याप्तम्। एवमेव हाल् टिकेट् अपि किमपि न भवति। तत्र परीक्षासमये अपि किं कर्तव्यम् इति विषये अपि सूचनां प्राप्तुं शक्नुमः। किञ्चित् समयं भवति, चिन्ता नास्ति। किन्तु अहं तु एवमेव वक्तुम् इच्छामि, शुल्कं प्रेषयन्तु कृपया। इदानीमेव शुल्कं प्रेषयन्तु। ये न प्रेषितवन्तः ते कृपया शुल्कं प्रेषयन्तु। अस्तु। प्रश्नाः नास्ति चेत् एकतामन्त्रं शान्तिमन्त्रं पठित्वा समापनं कुर्मः। नो चेत् वाट्सप् माध्यमे अपि मह्यं वार्तां प्रेषयन्तु, चिन्ता नास्ति, अहं समाधानं ददामि। अस्तु। प्रश्नाः नास्ति इति अहं चिन्तयामि। अस्तु। अनन्तरं गत गुरुवासरे कक्षा न आसीत्। कारणमपि वक्तुम् इच्छामि। अहं संस्कृतभारती कार्यं तु सम्यक्तया चलति भाग्यनगरे, किन्तु अन्यासु जिल्लासु कार्यक्रम संस्कृतभारत्याः संस्कृतप्रचारं सम्यक् नास्ति इति विचिन्त्य वयं भद्राचलम् इति सुप्रसिद्धं खलु नगरं गत्वा
तत्र एकं सम्भाषणाशिबिरं चालितवान्। चालयन् तत्र अहं गतवान्। साक्षात् शिबिरम्, अत्र शिशुमन्दिरमस्ति भद्राचले, शिशुमन्दिरे उषित्वा तत्रैव सम्भाषणाशिबिरं चालितवान्। तस्मिन् समसमये एव प्रातःकाले भद्राचलनगरे दर्शनसम्भाषणाशिबिरं, सायङ्काले समीपस्थग्रामम् अस्ति, किमस्ति, ग्रामं नास्ति, पट्टणमेव, अत्र कोल् मैन्स् सन्ति खलु, मणुगूरु सिंगरेणि मणुगूरु न, मणुगूरु न, सिंगरेणि नास्ति, कोत्तगूडें, सत्यं, कोत्तगूडें पट्टणे अपि विवेकानन्दकेन्द्रे तत्रापि द्वितीयसम्भाषणशिबिरं प्रातःकाले 10 1 तत्र भद्राचलं मध्ये, सायङ्काले 5 8 कोत्तगूडें प्रान्ते अपि चालितवन्तः। अहं तु श्वः एव अहम् आगतवान्। श्वः सायङ्काले एव अहं भाग्यनगरं प्राप्तवान्। अतः अद्य कक्षां स्वीकर्तुं शक्तः अभवम् अहम्। अस्तु, धन्यवादः। आगच्छन्तु, अहं प्रेषयिष्यामि, चित्रमपि प्रेषयिष्यामि। अस्तु, आगच्छन्तु। कृपया एकतामन्त्रस्य पठनम् एवं शान्तिमन्त्रस्य पठनमपि कुर्मः। प्रायः परश्व अन्तिमदिनं तु परश्वः एव प्रायः भविष्यति। परश्वस्थन कक्षा एव प्रायः अन्तिमकक्षा भवति इति अहं चिन्तयामि। आम्, आगच्छन्तु। एकतामन्त्रः कृपया कोऽपि आगत्य पठन्तु सम्यक्तया। लक्ष्मी सुरेश महोदय। यं वैदिका मन्त्रदृशः पुराणाः इन्द्रं यमं मातरिश्वानमाहुः वेदान्तिनो निर्वचनीयमेकं यं ब्रह्मशब्देन विनिर्दिशन्ति शैवायमीशं शिवयेत्यवोचन् यं वैष्णवा विष्णुरिति स्तुवन्ति बुद्धस्तथार्हन्निति बौद्धजैनाः सश्री अकालेति च सिक्खसन्तः शास्तेति केचित् प्रकृतिः कुमारः स्वामीति मातेति पितेति भक्त्या यं प्रार्थयन्ते जगदीशितारं स एक एव प्रभुरद्वितीयः। अस्तु, धन्यवादः। शान्तिमन्त्रस्य पठनम्। आम्, शान्तिमन्त्रः। ॐ महोदय, वाणी श्रीराम महोदय शान्तिमन्त्रस्य पठनं कारयतु। कृपया सर्वे अन्म्यूट् कुर्वन्तु, कृत्वा वयं मिलित्वा पठामः। वाणी श्रीराम महोदय पाठयति महोदय, पाठयतु कृपया। शान्तिमन्त्रः। ॐ सर्वे भवन्तु सुखिनः। ॐ सर्वे भवन्तु सर्वे सन्तु निरामयाः। सर्वे सन्तु निरामयाः। सर्वे भद्राणि पश्यन्तु। सर्वे मा
भाग भवेत् ओम शांति शांति शांति। अस्तु, धन्यवादः महोदय। धन्यवादः। धन्यवादः महोदय। परश्वः मिलामः। धन्यवादः। धन्यवादः ధన్యవాదాలు धन्यवादः महोदय।